इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी ह्यः नवदिल्ल्यां भारतीय लॉजिस्टिक इत्यस्याः नीतेः शुभारम्भं कृतवान्। संयुक्त राष्ट्र महासभायाः सप्तसप्ततितमे सत्रे भागग्रहणार्थं विदेशमंत्री डॉ एस जयशंकरः अद्यारभ्य सितंबर मासस्य अष्टाविंशति दिनांकं यावत् अमेरिकादेशस्य यात्रायां भविष्यति। अपि च क्रीडा वार्तासु भारतीय कुंतक क्षेपकः देवेन्द्र झझारिया इत्यनेन मोरक्को इत्यत्र समायोजितायां पैरा एथलेटिक्स ग्रैंड प्रिक्स इत्यस्यां स्पर्धायां कुंतक क्षेपं कृत्वा रजत पदकं प्राप्तम्। प्रियाः श्रोतारः, देशे कोरोना महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी ह्यः नवदिल्ल्यां भारतीय लॉजिस्टिक इत्यस्याः नीतेः शुभारम्भं कृतवान्। जनसभां सम्बोधयन् प्रधानमंत्री नरेन्द्र मोदी उक्तवान् यत् इयं नीति पारिस्थितिकी तन्त्रं सुदृढीकर्तुम् एका उत्तम प्रयासा वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना जन्मदिवसावसरे शुभकामनां प्रदत्तेभ्यः जनेभ्यः धन्यवादः ज्ञापितः। उक्तं च यत् एताः शुभकामनाः अधिकपरिश्रमं कर्तुं शक्तिं प्रदास्यति। तेन सर्वेषां जनानां प्रशंसा कृता यैः विभिन्न सामुदायिक सेवा पदक्षेपाय अयं दिवसः समर्पितः। असौ उक्तवान् यत् यदा वयं सामूहिक रूपेण अर्थव्यवस्था समाज पर्यावरण चेत्यादिषु क्षेत्रेषु कार्यं कुर्मः तदा वयं स्थायी समावेशी विकासस्य लक्ष्यं पूरयिष्यामः। ह्यः प्रधानमन्त्रिणः नरेन्द्र मोदिनः द्विसप्ततितमस्य जन्मदिवसस्य अवसरे रक्तदान अमृत महोत्सवान्तर्गतं भारतेन एकस्मिन्नेव दिवसे सर्वाधिकं रक्तदानं कृत्वा विश्वे नूतनं कीर्तिमानं रचितम्। इदं बृहत्तमं राष्ट्रव्यापि रक्तदानाभियानम् आसीत्। षट्सहस्राधिकेषु अनुमोदित शिविरेषु 90,000+ रक्तदातारः रक्तदानं कृतवन्तः। अभियानस्योद्देश्यं नियमितरूपेण गैर पारिश्रमिक स्वैच्छिक रक्तदानस्य विषये जागरूकताम् उत्थापयितुं तथा च रक्तं वा तस्य घटकानि वा उपलब्धानि सुलभानि सुरक्षितानि च इति सुनिश्चेतुम् आसीत्। संयुक्त राष्ट्र महासभायाः सप्तसप्ततितमे सत्रे भागग्रहणार्थं विदेशमंत्री डॉ एस जयशंकरः अद्यारभ्य सितंबर मासस्य अष्टाविंशति दिनांकं यावत् अमेरिकादेशस्य यात्रायां भविष्यति। स्वीय यात्रायाः प्रथमे चरणे न्यूयॉर्क नगरस्य यात्रावधौ डॉ एस जयशंकरः संयुक्त राष्ट्र महासभायां उच्चस्तरीय सप्ताहे भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं करिष्यति। अस्य सत्रस्य विषयः वर्तते अ वाटरशेड मूवमेंट ट्रांसफॉर्मेटिव सॉल्यूशंस टू इंटरलॉकिंग चैलेंजेस इति एकः जलप्रपातः क्षणः परस्परं सम्बद्धानां आह्वानानां परिवर्तनात्मक समाधानम्। वाणिज्योद्योग मंत्री पीयूष गोयलः अद्य सऊदी अरब देशस्य ऊर्जा मंत्रिणा प्रिंस अब्दुल अजीज बिन सलमान इत्यनेन सह आर्थिक निवेश समितेः उद्घाटनम् अपि च मन्त्रिस्तरीयायां घोष्ट्यां सहाध्यक्षतां कर्तुं द्विदिवसीयां यात्रां प्रति गमिष्यति। अपि च क्रीडावार्तासु भारतीय कुंतक क्षेपकः देवेन्द्र झझारिया इत्यनेन मोरक्को इत्यत्र समायोजितायां पैरा एथलेटिक्स ग्रैंड प्रिक्स इत्यस्यां स्पर्धायां कुंतकं क्षेपयित्वा रजत पदकं प्राप्तम्। पैरालिम्पिक्स स्वर्ण पदक विजेता देवेन्द्रः 97.6 मीटर पर्यन्तं कुंतकं क्षिप्त्वा रजत पदकं प्राप्तवान् इति वार्ताः।